सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। शिवकुमारः आगतेभ्यः 20 वर्षेभ्यः देहल्याः कस्मिंश्चित् कार्यालये लिपिकाररूपेण कार्यं कुर्वन् आसीत्। एतावता अपि कार्ये तेन पदोन्नतिः न प्राप्ता आसीत्। तस्य पत्नी तदीयम् असामर्थ्यम् उपहसति स्म। प्रतिवेशिनः अपि तं हीनभावनया पश्यन्ति स्म। एतस्मात् नितरां जुगुप्सितः सः कदाचित् सहोद्योगिनं कञ्चित् उपसर्प्य विषये अस्मिन् मार्गदर्शनं प्रार्थितवान्। सः सहोद्योगी अवदत्, भवान् विपणिं गत्वा सुन्दरीं काञ्चित् रामप्रतिमाम् आनीय गृहे परिशुद्धे स्थले प्रतिष्ठाप्य पूजां करोतु। श्रीरामस्य पुरतः सदा गन्धवर्तिकां ज्वालयतु। ॐ श्रीरामाय नमः इति भक्त्या जपन् 800 पुष्पाणि तस्मै अर्पयतु। अन्ते कर्पूरं प्रज्वाल्य नीराजनं करोतु। वर्षाभ्यन्तरे श्रीरामः भवन्तम् अभीष्टदानेन अनुग्रहीष्यति इति। शिवकुमारः अनन्तरदिने एव विपणिं गत्वा रामप्रतिमाम् आनीय भक्त्या पूजनम् आरब्धवान्। वर्षात् अधिकः कालः अतीतः, किन्तु तेन न किमपि फलं प्राप्तम्। असन्तुष्टः सः कार्यालये अन्यं सहोद्योगिनं स्वस्य समस्यां निवेद्य मार्गदर्शनं प्रार्थितवान्। अपरः सहोद्योगी अवदत्, श्रीरामः बहु प्राचीने काले आसीत्, अतः सः अप्रस्तुतः। श्रीकृष्णः तु अर्वाचीनः अस्ति, अतः भवान् रामस्य प्रतिमाम् अपसर्प्य श्रीकृष्णस्य प्रतिमां संस्थाप्य पूजां करोतु। अचिरात् एव भवान् सफलः भविष्यति इति। शिवकुमारः रामस्य प्रतिमां वातायनस्य पार्श्वे उत्पीठिकायाः उपरि प्रतिष्ठापितवान् आसीत्। अधुना सः रामस्य प्रतिमाम् अधः भूमौ संस्थाप्य तस्मिन् स्थले कृष्णस्य प्रतिमां प्रतिष्ठापितवान्। ततः सः बह्वीः धूमवर्तिकाः प्रज्वाल्य पूजाम् आरब्धवान्। तेन अवलोकितं यत् वायोः कारणतः धूमवर्तिकानां सुगन्धः भूमौ पतितस्य रामस्य दिशि एव गच्छति, न तु कृष्णस्य दिशि इति। अनुग्रहम् अकृतवता रामेण सुगन्धसुखम् अनुभूयते इत्येतत् सः सुतरां न असहत। सः अन्तः गत्वा कार्पासखण्डं किञ्चित् आनीय रामः यथा सुगन्धं न सेवेत तथा रामस्य नासापुटयोः अपूरयत्। अपरस्मिन् एव क्षणे सजीवमूर्तिः हसन्मुखः श्रीरामचन्द्रः शिवकुमारस्य पुरतः प्रत्यक्षः जातः। सः शिवकुमारम् उद्दिश्य, वत्स, वरः याच्यताम् इति अवदत्। आगतेभ्यः 15 मासेभ्यः अहं भवतः पूजां कुर्वन्नस्मि, किन्तु भवता कदापि दर्शनं न दत्तम्। अहं भवतः पूजां परित्यज्य कृष्णस्य पूजने यदा उद्यतः तदा भवता दर्शनं दीयते किम्? असूयावशः सन् दर्शनं किं दीयमानमस्ति भवता इति अपृच्छत् शिवकुमारः। तदा भगवान् रामः अवदत्, प्रियपुत्र, अद्यपर्यन्तम् अहं निर्जीवप्रतिमामात्रम् इति भवता चिन्तितम् आसीत्। अद्य मम नासापुटयोः कार्पासखण्डं पूरयता भवता अहमपि भवान् इव सजीवः प्रज्ञावान् जीवी इति अभिज्ञातम्, अतः एव मया दर्शनं दत्तम् इति।